घोरापापकाशगीतयानस्तन्वासन्तमया गिरिसन्धाभिचाकशेः गिरिसन्तास्ते विवर्गस्तवे शिवागिरिकृतान् गुरुमाहि गुंसेः पुरुषं जगता शिवेन वचसा त्वा गिरिसञ्चावजामसि जथानः सर्वमिदन्मदयप्रभुं सुमना असतार्यवोचदधिवक्ताप्रथमो देभ्यो विजगामहि च सर्वाजं वयं सर्वाश्च जातु धान्यो धराचेः पराशुभा अस्तोजस्ताम्रो अरुण उत्तमभ्रुः सुमङ्गलः ये चेनारुद्राभिदोजसुजाः सहस्रशोभे गारुहेणैमहि असोजो वसपतिनीलदेवो विलोहितः उदैनन्दोपादृशन्नदृशन्नुतः सदृशो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अधोजे यशस्वानो अन्तेभ्यो करन्नमः प्रमुञ्च धन्वनसमुभयो राम्यो राम दास्यते हस्तैकवः पराता भगवो भवाभियन्दनो कपटिनो विशल्यो